राम राम। अपि अहं दृश्ये मम वाणी श्रूयते इति आशासे कृपया सूचयन्तु। आम्, अस्तु अस्तु, अहं स्क्रीन् शेर् कृत्वा प्रारम्भं करोमि। गुरुरेव गतिर्गुरुमेव भजे, गुरुणैव सहास्मि नमो गुरवे। न गुरो परमं शिशुरस्मि, गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। वन्दे वन्दारुमन्दारमिन्दुभूषणनन्दनम्, अमन्दानन्दसन्दोहबन्धुरं सिन्दुराननम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये, जगतः पितरौ वन्दे पार्वती परमेश्वरौ। यस्याश्चोरश्चिकुरनिकरः कर्णपूरो मयूरो, भासो हासः कविकुलगुरुः कालिदासो विलासः। हर्षो हर्षो हृदयवसतिः पञ्चबाणस्तु बाणः, केशां नैषा कथय कविता कामिनी कौतुकाय, केशां नैषा कथय कविता कामिनी कौतुकाय। नमो नमः सर्वेभ्यः। राम राम राम। अद्य समापन दिवसः अस्ति। अस्माकं कोर्स् सम्यक्तया सञ्जातम्। अहम् आनन्दिता अस्मि। सर्वप्रथमं मत्पक्षतः अहं सर्वेभ्यः विद्यार्थिभ्यः सर्वाभ्यः च अहं धन्यवादान् व्याहरामि। भवन्तः आगत्य सम्यक् शृण्वन्तः सन्ति। अद्य प्रतिदिनम् अत्र आगत्य मम उत्साहं वर्धयन्ति इति सम्यक् श्रुत्वा प्रश्नानपि पृष्टवन्तः इति सर्वेभ्यः भवन्तः सर्वे धन्यवादभागाः सन्ति। अस्तु, अधुना ह्यः यथा उक्तवती एकं सारांशभूतं किञ्चित् प्रस्तुतीकर्तुम् इच्छामि अहम्। अद्यावधि यत् सर्वं पठितम् आसीत् तत् सर्वं तस्य विषये कवीनां किञ्चित् केवलं तेषां मुख्यविशेषान् एकवारं विहङ्गवीक्षणरूपेण पश्यामः। ततः पूर्वम् अद्य 8 वादने यदि भवत्सु केऽपि इच्छुकाः सन्ति तर्हि वीडियो फीड्बैक् दातुं शक्नुवन्ति। अद्य अवसरः लभ्यते, दीयते व्योमपक्षतः, अस्माकं पक्षतः वीडियो चलच्चित्रं तत्र प्रारम्भं कृत्वा भवन्तः एकनिमेषम् अवधि पर्यन्तं किञ्चित् वक्तुं शक्नुवन्ति। अवश्यं तत्र अवसरः दीयते। यदि केऽपि इच्छुकाः सन्ति तर्हि 8 वादने वयं पृच्छामः, तदानीं भवन्तः हस्तम् उद्घाटयन्तु। अद्य काचित् विशिष्टा अतिथि अपि आगमिष्यति, सा अपि वक्ष्यति। ततः पूर्वम् एकवारं वयं सम्पूर्णं सारांशरूपेण अत्र एकवारं रिवैस् कुर्मः। विशिष्टा अतिथिः आगता अस्ति, कृपया स्वागतं व्याहरतु। स्वागतं स्वागतं सुधा भगिनी, स्वागतं भवत्यै। भवती अत्र आगता इति अत्यन्तम् आनन्दिता अस्मि। मम कोर्स् मध्ये व्योम्नि अपि भवत्याः प्रारम्भदिनः अस्ति अद्य। सर्वेषां पक्षतः हार्दं स्वागतं व्याहरामि। नमस्ते भगिनी, धन्यवादाः। मम भागधेयः, अहमपि अत्र भागं वहन्ती अस्मि इति अतीव सन्तुष्टा अस्मि। सुधा भगिनी नमस्ते। नमस्ते, स्वागतं। नमस्ते नमस्ते भ्रातः। अहं झटिति समापयामि भगिनी, समाप्य दास्यामि भवत्यै। एवं सर्वप्रथमः कविः अस्माभिः पठितः आदिकविः एव, सः वाल्मीकिः अस्ति। वाल्मीकेः समयः सर्वैः अङ्गीक्रियते यत् पाश्चात्यैः अस्माभिः भारतीय साम्प्रदायिक तिथिरपि समयः अपि कालः 500 पूर्वसामान्यशकस्य। सः तस्य निवासः आसीत् गङ्गायाः तटं। सः रामायणं नाम आदिकाव्यं रचितवान्।
आदिकविं नमामि अहं। तस्य विशेषेण एव तस्य कविता प्रतिभया एव वयं सर्वे कविता मार्गं काव्य मार्गं च अनुसरामः। स एव प्रप्रथमः कविः अस्ति भूमौ धरायाम् अस्ति। रामायणं रामस्य काव्यम् अस्ति, सर्वे जानन्ति तद्विषये। तत्र तत् काव्यं सिम्प्लिसिटी सरलतायै तत् काव्यं विशिष्टमस्ति, प्रसिद्धमस्ति। रामः तत्र नायकः अस्ति। रामः सम्बद्धः राजा अपि अस्ति वाल्मीकिना सह अवसत्। अयं वाल्मीकिः रामस्य समये एव आसन्, अतः रामस्य समयः रामायणस्य समयः वाल्मीकेः समयः सर्वम् एकः एव अस्ति। अस्तु, अनन्तरकविः अस्ति कः? व्यासः। झटिति महाभारतस्य एव प्रस्तावः भवति। एतदपि पूर्वसामान्यशकस्य 500 वर्षात् पूर्वम् एव आसीत् इति मन्यते। तत्र समयः ऐतिहासिकसमयः। अयं यमुना नदी सम्बद्धः कविः अस्ति। अयं ऋषिः, महर्षिः व्यासमपि नौमि अहं। सः पराशरतनुजः। कथं तस्य जन्म जातम् इति सर्वम् अस्माभिः स्मृतम् आसीत् कक्षायां। युधिष्ठिरः तत्र सम्बद्धः राजा। व्यासोऽपि सिंहासन सम्बद्धः अस्ति। तत्र यदा महाभारत कथा प्रचलति स्म तदानीं सोऽपि जीवितः जीवन् एकं मुख्यं पात्रम् आसीत्। महाभारत ग्रन्थे सोऽपि एकः पात्रम् अस्ति। तत्र महाभारते अपि सरल पद्धतिरस्ति। शैली कथमस्ति नाम नेरेटिव्, कथानकशैली अस्ति, कथारूपेण प्रवहति। रामायणे महाभारते काव्यत्वलक्षणानि तु रामायणे अधिकानि सन्ति, महाभारते किञ्चित् न्यूनानि सन्ति, किन्तु सन्ति। अलङ्कारादीनां प्रयोगः आधुनिककाव्यादीन् इव न सन्ति रामायणे महाभारते च। पुनः ततः मुख्यकविः प्रथमः नाटककारः अस्ति भासः, यस्य नाटकानि लुप्तप्रायाणि आसन्। वयं केवलं नाममात्रेण तं जानीमः स्म। सपदि किम् अभवत्? कदाचित् तस्य नाटकानि एवं अव्यक्तानि जातानि। अव्यक्तरूपात् भासः व्यक्तरूपः जातः स्वनाटकरूपेण। अधुना बहु प्रसिद्धः भासनाटकचक्रमिति टी गणपतिशास्त्री महोदयेन तानि मुद्रितानि लोकाय प्रकटितानि च। तानि सिंपल सन्ति, सरल शैली अस्ति भासस्य। सः अपि वाल्मीकि व्यास इव कश्चन ऋषिः स्यात् इति वयं भावयामः। भासं नौमि। ततः अग्रिमकविः आसीत् कालिदासः। कविकुलगुरुः इति अस्य नाम। पुरा कवीनां गणनाप्रसङ्गे इति इत्यादिकं सर्वम् अस्माभिः पठितमासीत्। अस्य समयः अस्ति 100 सामान्यशकस्य प्रारम्भे अयं जीवितवान्। प्रायः विक्रमादित्यस्य द्वितीयस्य आस्थाने अस्य जीवनम् आसीत्। आस्थानकविरासीत् अयम्। अयं 3 नाटकानि 4 काव्यानि च रचितवान्। अस्य शैली अस्ति वैदर्भी शैली। नाटकानां नाम अपि एकवारं वदामि। सः लिखितवान् अभिज्ञानशाकुन्तलं, मालविकाग्निमित्रं, विक्रमोर्वशीयम् इति 3 नाटकानि। खण्डकाव्ये 2 मेघदूतं, ऋतुसंहारम् इति। पुनः महाकाव्यद्वयं रघुवंशं, कुमारसम्भवम् इति अस्य कृतयः सन्ति। तदग्रे भारविः आसीत्। भारविः अलङ्कारसम्प्रदायस्य प्रवर्तकः अस्ति। किरातार्जुनीयम् इति काव्यं सः रचितवान्। अस्य समयः आसीत् 530 पूर्वसामान्यशकस्य 30 उत्तर 500 वर्षे सः जीवितवान् इति कथं ज्ञायते? अधुना प्रश्नान् न निर्मितवती, अधुना समयः नास्ति इति। सः पद्यम् आसीत् किल, येनायोजिनवेश्म इति। रविकीर्तिरिति कश्चन जैनः स्वस्य कीर्तिः भारविरिव कालिदास इव इति शिलालेखं लेखितवान्। तेन अस्माकं ज्ञानं भवति भारवेः समयस्य। अस्य शैली किञ्चित् मिश्रिता शैली वर्तते, मिश्रमशैली वैदर्भी गौडी च। अयं द्वितीय पुलकेशिनः आस्थाने आसीत्
इति अस्माकं एवं शिलालेखैः ज्ञायते। पुनः माघः अस्ति। माघः पूर्णतया भारविना सह प्रेरितः स्वस्य काव्यं लिखितवान्। तस्य कार्यमस्ति शिशुपालवधम् इति। शिशुपालवधं नाम एकमेव काव्यं लिखितवान् सः। एवम् अस्य स्थानमस्ति श्रीमाल अथवा भीनमाला गुजरात प्रादेशिकः अस्ति अयं। वर्मलातः इति सम्बद्धः राजा। अस्य पितामहः तत्र कार्यं कृतवान्। वर्मलातसम्बद्धः शिलालेखादिकं सर्वं प्राप्यते, यस्मात् वयं माघस्य कालम् अनुमानेन जानीमः। अस्यापि शैली वैदर्भी गौडी मिश्रिता शैली वर्तते। नवसर्गगते माघे नवशब्दो न विद्यते इति अयं प्रसिद्धिं प्राप्तवान्। ततः अग्रे गच्छामः। काले भवभूतिरागच्छति। भवभूतेः समयः लिखितमस्ति तत्र 689 सामान्यशकस्य। अयं विदर्भ राज्ये पद्मपुर नाम प्रदेशेन सम्बद्धः अस्ति। अयं 3 नाटकानि रचितवान्। महावीरचरितं, मालती माधवम्, उत्तररामचरितम् इति। अस्यापि वैदर्भी गौडी मिश्रिता शैली वर्तते। सम्बद्धः राजा कः? यशोवर्मा। यशोवर्मणः आस्थाने अयमासीत्। अस्य उपनाम वर्तते भवभूतिः। अस्य वस्तुतः नाम किमासीत्? श्रीकण्ठः इति। अस्य पितुः नाम नीलकण्ठः, अयं श्रीकण्ठः इति। अयं भवभूतिरिति उपाधिं प्राप्तवान्। अस्य शब्दस्य अयं प्रयोगं कृतवान् कुत्र? स्वस्य पद्ये कृतवान्। सर्वप्रथमं सः महावीरचरितं लिखितवान्, रामस्य कथां, पुनः मालती माधवं लिखितवान्, ततः उत्तररामचरितं लिखितवान्। ततः अग्रे गच्छामः। बाणः आगच्छति। सः अपि अर्लि 8th सेञ्चुरी इति। अष्टमशतकस्य प्रारम्भे सः जीवितवान्। शोणा नदी, सः स्वयमेव लिखितवान् स्वस्य चरितं। शोणा नदी तीरे सः आसीत्। प्रीतिकूटनगरं तस्य नगरं नाम। अयं 2 गद्यकाव्ये लिखितवान्, हर्षचरितं, कादम्बरी च। अस्य शैली तु गौडी शैली। गौडी नाम कठिना शैली वर्तते बाणस्य। कादम्बरी रसानन्दे आहारोऽपि न रोचते इति प्रसिद्धिं बाणः प्राप्तवान्। बाणादन्याः सर्वे काणाः इत्यपि कश्चन कविः वदति। एवम् अस्य प्रतीतिरासीत्। एवं सः प्रसिद्धिं प्राप्तवान्। ततः अग्रे कविः बाणः हर्षवर्धनसम्बद्धः आसीत्। हर्षचरितं हर्षवर्धनस्य एव आसीत्। हर्षवर्धनस्य समयः अपि बाणस्य समयः एव तदानीमेव। हर्षवर्धनः राजापि कविरपि आसीत्। स्वयं लिखितवान्। नाटकानि 3 लिखितवान्। रत्नावली, नागानन्दं, प्रियदर्शिकेति। अस्य शैली वैदर्भी शैली अस्ति। सः राज्ञां पण्डितानां च आश्रयः आसीत्। बहुधा तान् सम्माननं करोति स्म, सम्यक् स्थापयति स्म स्वस्य आस्थाने। बहुदानशीलः आसीत्। विजेता राजा अपि आसीत्। महासम्राट् आसीत् भारतस्य। तेन कविरपि आसीत् इति अस्माकं संस्कृतज्ञानां कृते महान् उपकारः। एतादृशाः महानुभावाः सन्ति अस्माकं वाङ्मये स्मर्तुम्। अन्तिमः कविः अस्माकं आसीत् जगन्नाथः। सः 17शतकं सामान्यशके सः जीवितः आसीत्। काश्यां तस्य निवासः आसीत्। देहली राज्ञः आस्थाने सः विराजितः आसीत्। शाहजहान् प्रायः आसीत् तस्य पुत्रः दाराशिको इति। तस्य अयं शिक्षकः आसीत्। भामिनी विलासं लिखितवान्। लहरी काव्यानि लिखितवान्। तत्र स्तोत्रकाव्यानि सन्ति। लहरी नाम गंगा लहरी, यमुना लहरी इत्यादिकं लिखितवान्। सूर्यम् अधिकृत्य देवान् अधिकृत्य सर्वं लिखितवान्। अस्यापि वैदर्भी गौडी शैली वर्तते। अस्य मुख्यः ग्रन्थः अस्ति रसगंगाधरः इति। वयं काव्यानि पठामः इति कृत्वा काव्यशास्त्रं त्यक्तवन्तः, किन्तु तस्य प्रसिद्धः ग्रन्थः आसीत् रसगंगाधरः, यत्र सः अलङ्कारशास्त्रे स्वस्य एव पद्यानि तत्र किमुच्यते उदाहरणरूपेण अन्येषां कवीनां न दत्तवान्,
स्वयं रचितानि एव पद्यानि उदाहरणरूपेण दत्तवान् इति अस्य प्रसिद्धिः। अनेन मम प्रस्तुतिः समाप्यते। अहं सरयू भगिन्यै पुनः दास्यामि एतत् दायित्वं। नमो नमः। सरयू भगिनी, भवती प्राप्नोतु। नमः सर्वेभ्यः। सुन्दरया मनोहरया च शैल्या एतावद्दिनं कक्षां सुगमं सरलेन संस्कृतेन छात्रानुकूलया शैल्या चालितवत्यै उषा भगिन्यै हार्दं धन्यवादान् समर्पयामि। अद्य प्रसिद्धसंस्कृतकवीनां परिचयः प्रथमो भागः इत्यभिधायाः कक्षायाः अन्तिमं सत्रमस्ति। सत्रस्यास्य मुख्यातिथिरूपेण उपस्थिता अस्ति डॉक्टर सुधा के महोदया। तत्र भवती कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य शिक्षणसमित्याः सदस्या सती आदर्श संस्कृत महाविद्यालये सहायकाचार्यपदवीम् अलङ्करोति। अस्याः मार्गदर्शने स्नातकपूर्व स्नातकोत्तर पदवी छात्राः गतेभ्यः 20 वर्षेभ्यः अध्ययनम् अकार्षुः। तत्र भवत्या ध्वनिदीपिका नाम्न्याः ऋग्वेदस्य टीकायाः डॉक्टर रंगन रामकृष्णन वर्येण लिखितायाः पुनरीक्षणं कृतम्। पुराणविषयान् सामाजिकवस्तु च आधृत्य नृत्यप्रशिक्षणं प्राप्नुवद्भ्यः स्नातकपूर्वपदव्याः छात्रेभ्यः पाठ्यांशश्च संरचितः। तत्र भवत्याः उपचतुर्दश शोधलेखाः विविधासु सम्मानितासु शोधपत्रिकासु प्राकाश्यं गताः। तत्र अनया निर्देशिताः 15 रङ्गभूमिप्रस्तुतयः रमन्ते कुत्र देवताः इत्येवं प्रभृतयः सम्मानितकलाविद्भिः प्रस्तुतीकृताः। इत्थं बहुविधैः कर्मभिः संस्कृतमातुः परिचर्यायां स्वात्मानं नियोजितवती तत्र भवती सप्रणति प्रार्थ्यते स्ववचसा अस्मान् अनुगृह्णातु इति। सुधा भगिनी। नमः सर्वेभ्यः, नमः सभायै। धन्यवादाः भगिनी सरयू भगिनी। अत्र उषा भगिन्या सर्वमपि उक्तमिति मम भाति। मम आशीर्वादादिकं कर्तुं मम योग्यता अस्ति वा न वा इति न जाने, परन्तु यथा सरयू भगिन्या उक्तं तथा संस्कृतमातुः परिचर्या एव व्रतरूपेण स्वीकृता अस्ति सर्वैः तथा मयापि। तस्मात् किञ्चित् अत्र वक्तुं निर्दिष्टा अस्मि। तत् यत्किञ्चित् स्फुरति मम अल्पबुद्धौ तत् अत्र वक्तुम् इच्छामि। कविकुलगुरोः कालिदासादारभ्य इत्युक्ते कवेः वाल्मीकिवर्यादारभ्य बहूनां कवीनां जीवन कालदेशादीन् तेषां कृतीनां विवरणानि इति सर्वानपि विषयान् अधिकृत्य श्रुतमेव भवद्भिः उषा भगिन्याः कक्षासु अधुना। तस्यैव पुनरावर्तनमत्र निष्प्रयोजनमित्येवं मन्ये। एवं प्रशस्तकवीन् अधिकृत्य किञ्चित् ज्ञातुम् औत्सुक्यं कथं भवेत् तथा तेन किं प्रयोजनम् इति चर्चा भवतु इत्येव मम निर्देशः आसीत्। प्रथमतया कवयः काव्यानि च इति अस्माकं जीवने कथं स्थानं वहन्ति, कथम् अस्मान् प्रभावयन्ति इति चिन्त्यते चेत् मम मनसि किञ्चित् स्फुरति। तत् भवद्भिः सह संविभक्तुम् इच्छामि। अत्र यथा वैज्ञानिकक्षेत्रे नूतनानि आविष्करणानि तथा प्रगतयः यन्त्राणां परिकल्पनेन मानवप्रयासस्य न्यूनीकरणम्, एवं नवीनतन्त्रादिभिः आरोग्यक्षेत्रे आतुरसेवायां तथा प्रकट्यमानानि प्रगतिपदानि इति यानि मानवकल्याणकराणि साधनानि मानवराशेः कृते कृतकृत्यतां ददति। ततः मानव मनसां भावुकत्वं तथा सौन्दर्यसङ्कल्पं प्रणयातुरत्वं प्रकृतिसौन्दर्य आस्वादनम् इति मनसः मृदुलतरभावान् पोषयन्ति काव्यानि। कोऽपि किमपि वक्तुम् इच्छति इति भाति। उषा भगिनी, सरयू भगिनी वा किञ्चित् पश्यतु।
अन्ते समयः दीयते भगिनी, तेभ्यः पुनः समयः दीयते, भवती वदतु, पुनः पृच्छामः तान्। अस्तु अस्तु अस्तु, अहम् अधिकं समयं न स्वीकरोमि। एवं तदेव मनसः, अस्माकं मनसा मृदुलतरभावान् एव पोषयन्ति, टेण्डर् फीलिङ्ग्स् इति वदामः किल, तान् पोषयन्ति काव्यानि। तेषां रचयितारः अत्यपूर्वान् भावान् दीपयन्ति मनस्सु तेषां काव्यद्वारा। एवं काव्यवाचनेन अलौकिकसौन्दर्यं श्राव्यदृश्यानुभूतीनां प्रसरः अस्माकं मनस्सु भवति। एषः प्रसरः अस्मान् प्रजापतिसमान् करोति इत्येव मम भाति। इत्युक्ते अस्माकं लौकिकजीवने यद्यत् न साध्यं तत्सर्वं कवितालोके साध्यमस्ति। भवद्भिः तत् अनुभूतं वा न जाने, परन्तु कविः क्रान्तदर्शी अस्ति। एवम् औट् आफ् द बाक्स् थिङ्किङ्ग् इति यद् वयं वदामः, तत् औट् आफ् द बाक्स् थिङ्किङ्ग् इति यदस्ति तत् नास्ति चेत् कोऽपि कविः भवितुं नार्हति। तथा एवं विज्ञानक्षेत्रेषु यानि साधनानि अस्माकं कृतकृत्यतां ददति, तथा एव कवीनां कल्पनानि तथा काव्यानि, तेषु सञ्चारः इत्युक्ते काव्यरूपेण ते यान् लोकान् अस्माकं पुरतः प्रकटयन्ति, तेषु लोकेषु वयं यदा सञ्चरामः तथा तैः सञ्चारैः वयं यत् किम् अनुभवामः मनसि, तत्तु काव्यात् विना केनापि न साध्यते इति मम विश्वासः। अहं पैशन् इति यत् वयं वदामः, तेनैव अहं वदन्ती अस्मि एवं वा, तत् अन्यैः अपि एवमेव अनुभूयते वा इति न जाने, परन्तु मम अनुभवः तथा अस्ति। न केवलं तावत्, कस्यापि काव्यस्य पठनसमये वयम् अस्मात् लोकात्, इत्युक्ते लौकिकतया भूलोकात् इति अहं न वदन्ती अस्मि, इत्युक्ते एष समाजः अस्ति, अद्यतनलोकः अस्ति, तस्मात् लोकात् कवेः काव्यरूपं लोकं यदस्ति तस्मिन् भवामः। तदा किं भवति, अस्माकं एवमेव अलौकिका अनुभूतिः भवति अस्माकं। न केवलं तावत्, मनसा तथा विकारेण अपि कवेः लोकस्य कृते, तत्कृते लोकं प्रति, कवेः काव्यलोकं प्रति, तथा तदातन कवेः कालदेशादिभ्यः यत् सज्जीकृतं भवति, तस्मिन् लोके वयं सञ्चरामश्चेदेव तेषां काव्यानां सम्यक् अवलोकनम् अवगमनं च भवति इति मम भाति। इत्युक्ते एनेक्डोट् वत् किञ्चित् वदामि। यदा कस्यापि शिशोः कृते रामायणम् आख्यातमासीत् केनापि, तस्यैव शिशोः पितामहेन किञ्चित् उक्तं रामायणम् अधिकृत्य, एवं रामस्य सीतायाः मध्ये विप्रयोगः अभवत्। सीता तत्र लङ्कायां अतीव दुःखिता सति, रामदर्शनार्थम् अतीव विलपन्ती एव तत्र आसीत् सा इत्यादिकं यदा सः वदति स्म, तदा अद्यतन शिशवः कथं सन्ति इति भवन्तः सर्वे अपि जानन्ति। तेषां तु इत्युक्ते दे आर् बोर्न् इन् टु अ टेक्निकल् वर्ल्ड्। अस्माकं शैशववत् तेषां तदा मुग्धता अधिकतया नास्ति इत्येव मम भाति। तदा टेक्निकल् वर्ल्ड् इत्युक्ते gadgets and visual media, these are the things they rule them. तथा तादृशकाले वयं भवामः। तथा किम् अभवत् इत्युक्ते शिशुः पृष्टवान् स्वस्य पितामहं, किं सीता किमपि SMS अथवा वाट्साप् कर्तुं न शक्नोति वा? एवं तो अत्र एव
इव एतत् किञ्चित् नर्म इव अथवा हास्यम् इव भासेत, परन्तु तस्य शिशोः ड्राबैक् अथवा शॉर्ट्कमिंग किम् आसीत् इत्युक्ते तस्य मनसा तस्य रामायणस्य कालं प्रति संक्रमणं न अभवत्। तस्मात् सः शिशुः अथवा यः कोऽपि वा एवं पृच्छेत्। परन्तु अस्माकं कृते सा एव सूचना। कस्याः अपि कवेः कृतिः यदा पठ्यते, कस्याः अपि कवेः जीवनकालं, जीवनसमाजं, तस्य जीवनोद्देशं, तस्य जीवने तस्य साधनाः इत्यादिकं वयं यदा पठामः, तदा तस्य कालं प्रति मनसा संक्रमणं भवति चेदेव तस्य काव्यानाम् उद्देशाः तस्य काव्यस्य आत्मा अस्माभिः स्पृश्यते, नो चेत् तथा न भवति। तस्मादेव कवीनां कवीनां कृते किमर्थं पठनीयं, तेषां कृतयः सन्ति, तेषां कृतिः वयं पठामः। तासु कृतिषु यानि सौन्दर्याणि दृश्यन्ते, भाषासौन्दर्यं वा, व्याकरणसौन्दर्यं वा, प्रयोगसौन्दर्यं वा, तथा अर्थसौन्दर्यं वा, वाचां सौन्दर्यं वा, एवं अलौकिक सौन्दर्यस्थानानि बहुधा सन्ति काव्येषु, तानि पठामः। किमर्थं? कवीनां जीवनदेशकालादि विवरणानि किमर्थम्, अस्माकं किं प्रयोजनम् इत्युक्ते एतदेव प्रयोजनं। तेषां काले समाजः कथम् आसीत्, समाजस्य रीतयः काः आसन्, तथा समाजे जनाः तेषां चिन्तनं कथम् आसीत्, तत्र पैट्रियार्कल सोसाइटी आसीत् वा तथा मैट्रियार्कल सोसाइटी आसीत् वा, तयोः अन्तरं किम् आसीत्, एवं सर्वं वयं जानीमश्चेदेव काव्यस्य परिपूर्णतया आस्वादनमपि भवति। तस्मात् यत् या विवक्षा अस्ति कवेः, तत् अस्माभिः सम्यक् अवगम्यते। तस्मात् कवीनां परिचयः, कवीनां देशकालादीनां ज्ञानम् इत्यादिकम् अतीव प्रधानम् इत्येव भाति मम। एवं वाल्मीकेः आदिकाव्यम् इति स्वीकुर्मः चेत् तत्र धीरोदात्तनायकस्य लक्षणानि कानि इति वयं सम्यक् द्रष्टुं शक्नुमः। तथा एवं सर्वे अपि धीरोदात्तनायकानाम् एव विषये लिखितवन्तः इति न, परन्तु धीरोदात्तनायकानां लक्षणानि वयम् अपि अस्माकं जीवनेषु कथमपि आनेतुं शक्नुमः वा। वयमपि तथा तेषां जीवनं कथम् आसीत्, तेषां सत्यनिष्ठा का आसीत्, तेषां समाजसेवनं कथम् आसीत् इति रामो राज्यम् उपासित्वा इति वदति कविः वाल्मीकिः। सो यः कोऽपि राजा भवेत्, सः पौरः भवेत्, अस्माकं शास्त्रेषु यद् दृश्यते तत्तु केवलं धर्मः इत्युक्ते राजधर्मः, पौरधर्मः, पुत्रधर्मः, स्त्रीधर्मः, पत्नीधर्मः, तथा कुत्रापि एतावत् पर्यन्तं वयं द्रक्ष्यामः चेत् अन्वेक्षकीत्रयी वार्ता दण्डनीतिश्च सा भवेत् इति चतुष्टयेषु यद्यद् दृश्यते तत्र कुत्रापि अधिकारः इति पदं न दृश्यते एव। अधिकारः इत्युक्ते किम्? अद्य वयं राजतन्त्रे अधिकारः इत्येव शृणुमः सर्वदा। राज्ञः प्रजासु अधिकारः नासीत्, परन्तु राज्ञः प्रजाः प्रति धर्मः आसीत्, स एव राजधर्मः। तथा पौराणां जानपदानां च राजानं प्रति तथा राज्यं प्रति धर्मः आसीत्, तदेव पौरधर्मः। एवं सर्वासु अपि कृतिषु वयं किं द्रष्टुं शक्नुमः इति विश्लेषिते सति
एवमेव तद्दृश्यते धर्मः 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 इति। एवं तस्मादेव अहम् उक्तवती सौन्दर्यसङ्कल्पं मानवमनसां भावुकत्वम् एतयोः परिपालनं च भवेत् चेत् मानवराशिः अतीव उत्कृष्टः भवति इति मम भाति। तस्मादेव पुरातनकालेषु तान्त्रिकज्ञाने ये विद्वांसः आसन्, इत्युक्ते अद्य टेक्निकल् पर्सनालिटीस् वदामः किल, टेक्निकल् पर्सन्स्, पीपल् हु आर् ट्रेन्ड् इन् टेक्निकल् सैड्, तथा ये आसन् अहं तान् न्यूनीकर्तुं न इच्छामि, परन्तु तेषां तु समाजे सेकेण्डरी इम्पार्टेन्स् एव आसीत्। शास्त्राध्ययनं कैः कृतं स एव आसन् गुरुस्थाने। तस्मादेव चातुर्वर्ण्ये ब्राह्मणस्य उत्कृष्टा स्थितिः, तस्य गुरुस्थानं च। परन्तु अद्य यस्मिन् क्षेत्रे वयं धनसम्पादनम् अधिकतया कर्तुं शक्नुमः, तस्मिन् क्षेत्रे एव सर्वे अपि कार्यं कर्तुम् इच्छन्ति, तथा तत्क्षेत्रमेव उत्कृष्टमिति सर्वे चिन्तयन्ति। तत् यथा इत्युक्ते तत् अस्माकं कृते काव्यानां कवीनां च अध्ययनं किमर्थम् इत्युक्ते एतदर्थमेव, मानवमनसां भावुकत्वं यत् पोषयति तद्भवति काव्यं। ते भवन्ति कवयः। अस्माकं इत्युक्ते प्रैमरी लेवल् स्कूल्स् इति वदामः, तस्य प्रथमस्तरात् आरभ्य एवं कवीनां काव्यानां च अध्ययनं भवति चेत् तेषां कृते मोरल् सैन्स् इति यत् आसीत् पूर्वं, तत् पुनः अपि तत् मोरल् एजुकेशन् इति साध्यते तत् कर्तुम् इति भाति। तस्मात् तेषां मनसि भावुकत्वं यदस्ति तत् पोष्यते, तदा तेषां केपासिटी टु इमेजिन्। अद्य तु सर्वम् अस्माकं चलदूरवाणी मध्ये तथा लैपटॉप मध्ये तथा टीवी इति अस्माकं सर्वं स्क्रीन् मयम् अस्ति। स्क्रीन् मध्ये यद्यद् दृश्यते तत्रैव भवति बुद्धिः, तत्रैव छात्राणां श्रद्धा, तद्द्वारा एव अध्ययनम्, एवं सर्वमपि स्पून् फेड् इव भवति। परन्तु यदा वयं किञ्चित् पठामः, तत्र यद्यद् दृश्यते तस्मिन् काव्ये वा नाटके वा गद्यकाव्ये वा पद्यकाव्ये वा चम्पूमध्ये वा यद्यद् दृश्यते तत्सर्वं अस्माकं बुद्धौ चित्ररूपेण यथा भाति, तथा केपासिटी टु इमेजिन्, तत् इमेजिनेशन् तत् वर्धते, तथा तेषां क्रियेटिविटी सर्गात्मकता अपि वर्धते। एवं कविकाव्यादीनां परिचयः, कविकाव्यादीनाम् अध्ययनं सर्वथा प्रधानं तथा लाभदायकम् अपि अस्ति इत्येव मम चिन्तनम् अस्ति। कवीनां कृतीनां च विषये भगिन्या सर्वमपि उक्तमस्ति। तत्र मम वक्तव्यं किञ्चित् नास्ति इत्येव भाति। एवं अत्र माम् आहूय व्योमा संस्थायाः कृते अस्मिन् कोर्स् इति यत् आरब्धमासीत् तस्य समुपहार कक्षायां किञ्चित् वक्तुम् अवसरं दत्तास्मि इति अतीव धन्यास्मि। वेङ्कटभ्रातः भवद्भ्यः अपि धन्यवादान् व्याहरामि, तथा मम सखी उषा भगिनी, तस्याः कृते मम आत्मार्थधन्यवादाः। सर्वेषां छात्राणां कृते मम शुभाशयाः। धन्यवादः। स्ववचसा छात्रान् उद्बोधितवत्यै सौपस्थित्या अस्मान् धन्यं कृतवत्यै तत्र भवत्यै भगिन्यै हार्दं धन्यवादान् समर्पयामि। वयं सर्वे कृतपुण्याः। तत्र अस्मिन् सन्दर्भे भवती आगत्य उद्बोधकविषयान् उक्तवती। किमर्थं काव्यादीनां पठनं कर्तव्यं, किमर्थं च कवीनां जीवितम् अस्माभिः पठनीयम् इति बहु उत्तमरीत्या
उक्तवती भगिनी, धन्यवादाः। उदाहरणं सम्यक् उक्तवती सुधा भगिनी। सोदाहरणं सर्वं कथं कुतः काव्यं पठनीयम् इति सम्यक् उक्तवती भगिनी। धन्यवादाः। मम वर्गे भवती आगतवती इत्येव अत्यन्तम् आनन्दम् अनुभवामि अहं। धन्याः। वचांसि श्रुत्वा इतोपि एव अहम् आगतवती इति ममापि महान् सन्तोषः भगिनी। सुधा भगिनी, एकं विषयं वक्तुम् इच्छामि, एनेक्डोट् एकम्। आङ्ग्लभाषया वदामि यतोहि सर्वे जानीयुः इति। यद्यपि संस्कृतछात्राः सन्ति, there was one very good orator. He used to attend functions and give speeches and other things. So one day one person invited him, so why don't you come and give a speech on this subject. So then he said, how much time do I have? The person said, you have 1 hour. Okay, then this person said, okay, I can come next week. Then another person came and asked the same person and invited him for the talk and asked, why don't you come and speak in our forum? He said, how much time are you giving me? He said, half an hour. Then this fellow said, then you come after 15 days. Then another person came and said, you have to speak within 15 minutes. Then he said, you come after 2 months. Now, the knowledge, the way you presented the summary of why we should study the poets and the Jivana of poets and the Kavyas, the summary that you gave is the rich experience that you have in 15 years, which you could give in 15 minutes. And the invitation, I spoke to you only about 4 or 5 days back, not 4. So that is the greatness of the jnana which you are possessing, and definitely it was very useful for us, for the students, and we understood the crux of this. And this I have personally experienced when I read the book called, in Hindi, I read a book called Paniniya Kalina Bharatavarsh. So one of my gurus said that, why don't you read this book? Then I said, it is about, we were all Vyakarana students. Then he said, how India existed during how must have our country existed during the time of Panini. So that we can come to know from by reading his sutras itself. Though it is a grammar sutras, we can understand how Bharata was there at that time. So then when I read that book, I understood. Reading about a Kavi and not only gives the Samajika Sthiti and other things that you explained, it gives a wide perspective of the Kavi, the Sthiti and the Bhavana, the situation, and how he becomes a Kavi, the creative effort that is involved, etc. All those exposure I got only when I read that, and now I realized when the Spandana happened, when you also told some of these points and some interesting points. Thank you, Bhagini, for your presence and your enlightening talk. Thank you. Thank you. Thank you so much. धन्यवादः भगिनी। पंचदशेभ्यः वर्षेभ्यः संस्कृतभाषायाः तस्य वाङ्मयस्य च अध्यापनं पद्यगद्यानां संरचनेन संस्कृतमातुः सेवां कुर्वती अस्ति। तत्र भवती उषा भगिनी। भवत्याः सरलं छात्रानुकूलं च व्याख्यानं छात्रेषु संस्कृताध्ययने रुचिम् उत्पादयति। अतः तत्र भवती इत्थमेव संस्कृतसंस्कृतिप्रसारं व्योमद्वारा अग्रेपि अनुवर्तयतु इति सविनयं सम्प्रार्थयामहे। कक्षेयम् अद्यैव समाप्तिं गच्छति इति मनः यद्यपि खिद्यते, तथापि अग्रे ईदृशा एव छात्रोपकारकाः बह्व्यः कक्ष्याः भवत्या क्रियन्ताम् इति आशास्महे। प्रसिद्धानां संस्कृतकवीनां परिचयः तत्र भवत्या उषाभगिन्या प्रचलितासु कक्षासु प्रदत्ताः। अतस्तत्र भवत्यै सप्रणति व्योमपक्षतः धन्यवादं समर्पयामि। तत्र कक्षायां भागं गृहीत्वा कक्षायाः यशसे कारणीभूतेभ्यः सर्वेभ्यः छात्रेभ्यः
सेवाव्रतिभ्यश्च व्योमसंस्थायाः पक्षतः हार्दं धन्यवादं वितनोमि। अग्रिमं कार्यकलापम् उषा भगिनी निर्वहतु इति सम्प्रार्थये। किञ्चित् अस्माकं व्योमपक्षतः वक्तुकामास्मि। अहं व्योम्नि कार्यं करोमि, भ्रातृभ्यां सह कार्यं कृत्वा मम जीवनं धन्यं मन्ये। अत्र आगत्य एव अध्यापनवृत्तिः मम अत्यन्तम् इष्टतमम् अस्ति। अत्र आगत्य पूर्णभावम् अनुभवामि, पूर्णत्वम् अनुभवामि इति सर्वप्रथमं भ्रातृभ्याम् अहं धन्यवादान् व्याहरामि। भवद्भ्यः छात्रेभ्यः किञ्चित् वक्तुकामा अस्मि, अधिकं समयं न स्वीकरोमि। तत्र एक विनतिः वर्तते। भवन्तः अस्माकं पाठान् शृण्वन्ति, अत्र आगत्य अस्माकम् उत्साहवर्धनं कुर्वन्ति इति धन्यवादभाजः एव। तथापि किञ्चित् अस्माकं वयं स्मः नान् प्राफिट् आर्गनैजेशन्, नाम संस्कृतसेवायै वयं कार्यरताः स्मः। सर्वे मिलित्वा तत्र मल्टीमीडिया प्रोडक्ट्स्, सीडीस् सर्वं सीडीस् पूर्वं निर्माणं कुर्मः स्म। अधुना पेन् ड्रैव्स् रूपेण अस्माकं सामग्री प्राप्यते। एवमस्ति अस्माकं। पश्यन्तु, अत्र 33,000 कमिटेड् लर्नर्स् सन्ति। वीडियो रिकार्डिङ्ग् सर्वं निःशुल्कमेव दीयते। किञ्चित् प्रोडक्ट्स् सन्ति येभ्यः वयं धनं स्वीकुर्मः, तावदेव। भवन्तः सर्वे तत्र डोनेशन्स् पूर्वमेव दत्त्वा अस्मान् प्रोत्साहं कुर्वन्ति इति पूर्वमेव धन्यवादान् व्याहरामः। इतोपि साहाय्यं केवलं धनरूपेण न, इतोपि सम्यक् रूपेण बहूनि स्थानानि सन्ति यत्र भवन्तः आगत्य साहाय्यं कर्तुं शक्नुवन्ति। सर्वप्रथमम् अत्र कक्षायां यद् उच्यते तत् पठन्तु, भवतां जीवने तस्य उपयोगिता भवतु इति प्रथमं साहाय्यं। ततः ये छात्राः अत्र आगन्तुकामाः सन्ति, संस्कृतं ज्ञातुकामाः सन्ति, तेभ्यः समाचारदानेन वयमपि धन्यभाजः भवामः। व्योमा प्रोडक्ट्स् सन्ति अस्माभिः बहु श्रमेण बहु घण्टाः पर्यन्तम् अत्र उपविश्य कार्यं कृत्वा दिनरात्रि अपि अत्र व्योम्नि कार्यं कुर्वन्ति, कार्यरताः सन्ति। एते सेवाव्रतिनः इति उच्यन्ते। We are not employees. There are no employees in Vyoma. There are only सेवाव्रतीस्। वयं सेवारूपेण एव कुर्मः। किञ्चित् अस्माकं दीयते केवलं जीवनचालनाय, अन्यत् सर्वं वयम् एवं संस्कृतसेवार्थम् एव, तदेव अस्माकं मुख्यं फलं वर्तते। अत्र कार्यं कुर्वन्तः तत् भवन्तः स्वीकुर्वन्तु, तस्य प्रचारं प्रसारं कुर्वन्तु इति अनेनापि सहायं भवति अस्माकं। पुनः प्रत्येकं रूप्यकमपि अस्माकं सहायार्थमेव भवति, तस्य सदुपयोगिता एव भवति। अत्र एकमपि रूप्यकं तत्र नष्टं न भवति भवताम् अत्र ददति चेत् इति सविनयं निवेदयामि। पुनः दानविषये किञ्चित् अस्माकं संस्कृत उच्यते, दातव्यमिति यद्दानं दीयते अनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं। सात्विकदानमेव वयं स्वीकुर्मः, भक्त्या दीयते, श्रद्धया दीयते। एवम् एते सम्यक् कार्यं कुर्वन्ति इति आशीर्वादभावेन यद् दीयते तदेव वयं स्वीकुर्मः। मनसा वचसा कर्मणा अपि संस्कृताय एव तस्य उपयोगं कुर्मः इति। पुनः वयं धनं न दद्मः संस्थां प्रति, तदपि क्लेशः नास्ति, किन्तु भवता दत्तं धनस्य अत्र सम्यक् उपयोगः भवति इति वयं पात्राणि स्मः, सत्पात्राणि स्मः इति अत्र वदामि, वक्तुकामास्मि।
पुनः कथं वयं दातुं शक्नुमः इत्युक्ते अत्र विधानानि अत्र प्रदर्श्यन्ते। एवं डोनेट बटन अस्ति अस्माकं संस्कृत फ्रॉम होम इत्यत्र एवं डोनेट बटन वर्तते। तत् तत्र गच्छन्ति चेत् रेजर पे इति किञ्चन मार्गमस्ति येन झटिति भवतां विना क्लेशं धनदानं भवति। पुनः अत्र नेफ्ट इत्यादिकं तत्कृते अकाउंट नंबर सर्वं दत्तमस्ति। गूगल पे इत्यादिकमपि अस्ति। चेक इत्यादिकमपि दातुं शक्नुवन्ति। एवं सर्वे विकल्पाः सन्ति। येन केनापि मार्गेण भवन्तः यदि तत्र समस्या अस्ति चेत् यदि डोनेशन दाने कापि समस्या भवति चेत् अस्माकं सपोर्ट नंबर वर्तते तत्रापि भवन्तः कॉल कर्तुं शक्नुवन्ति। पुनः ये नॉन रेसिडेंट इंडियंस भारतदेशे न वसन्ति ये भारतीयाः तेषां कृते अस्माकं यूएस साइट अपि वर्तते। यदि कापि समस्या अस्ति चेत् अत्र संख्या दत्ता अस्ति तत्र अवश्यं दूरवाणीं कुर्वन्तु। अधुना पेपाल रूपेण अपि दातुं शक्नुवन्ति। पेपाल माध्यमेन अपि दातुं शक्नुवन्ति। एतत् गूगल पे अस्ति। गूगल पे माध्यमेन अपि दातुं शक्नुवन्ति। पुनः अत्र एकमन्यत् वायर ट्रान्स्फर इत्यपि कर्तुं शक्नुवन्ति। भ्रातरौ एते अस्माकं कांटेक्ट् सन्ति। अत्र स्थापयामि स्थगयामि। यदि भवन्तः लेखितुम् इच्छन्ति लिखितुं शक्नुवन्ति। कृत्वा अवश्यम् अस्मान् भवन्तः आनन्द भाग कुर्वन्तु इति सविनयं प्रार्थये। नमो नमः। सरयू भगिनी। अधुना ये वक्तुकामाः सन्ति फीडबैक रूपेण किञ्चित् वक्तुम् इच्छन्ति चेत् हैंड रेस कुर्वन्तु। अहं सर्वेषां अत्र उद्घाटितानि हस्तानि अधः करोमि। भवन्तः अधुना हस्तम् उद्घाटयन्तु। ये वक्तुकामाः सन्ति वीडियो अपि भवितुम् अर्हति। चलचित्रेण माध्यमेन अपि वक्तुं शक्नुवन्ति। जाना अय्यर भगिनी। Please keep your feedback very short, कृपया, and come tell the real point and real thing that touched you. If there are any improvements that we have to improve, please tell that also. You can use any language. Sanskritameva iti nasti. You can speak in English also, or whatever you want to speak, you can tell up to us. Whatever is useful for us, you feel you can share with us. Your happiness, whatever. Vijaya Bhagini. भवत्या बहु उन्नतकार्यं कृतं भगिनि। बहु सम्यक् आसीत्। एतत् सर्वं बहु बहु मुख्य कवयः। वाल्मीकिः, व्यासः, कालिदासः, पाकः, अनन्तरं भारवी, भवभूतिः, क्षन्तव्याहं किञ्चित् जातं तत्र। एकनिमेषं भगिनि, किञ्चित् जातं तत्र। क्षन्तव्याहम्। अधुना वदतु भगिनि। क्षन्तव्या। अधुना श्रूयते भगिनि। मध्ये किञ्चित् जातम् अतः न श्रुतम्। भवत्याः एतत् सर्वम् उन्नतकार्यम् आसीत् भगिनि। कलेक्शन् आफ् इन्फर्मेशन्स् आफ् आल् द कवयवः डीटेल्स्। वाल्मीकिः, व्यासः, कालिदासः, अनन्तरं भारविः, माघः, भवभूतिः, बाणः, हर्षवर्धनः, जगन्नाथः, अनन्तरं मल्लिनाथः अपि बहु मुख्यकार्यमपि सः अपि मुख्यकार्यं कृतवान्। परन्तु भवत्याः कलेक्शन् आफ् इन्फर्मेशन् एतत् बहु किञ्चित् समयमस्ति, परन्तु बहु मुख्यविषयाः भवत्याः एतत् सर्वं दत्तं। बहु बहु उन्नतकार्यम् आसीत्। बहु धन्यवादः। भवतः भगवतः कृपा भवत्याः सर्वे समये प्राप्तुम् इति मम इच्छा। धन्यवादः भगिनि। बहवः धन्यवादाः। अवश्यम्। People who are giving feedback, I request you to switch on the video. It will help us for our website and video testimonials. अन्ये सन्ति चेत् हस्तम् उद्घाटयन्तु कृपया, यदि वक्तुम् इच्छन्ति।
विजया भगिनी भवत्याः हस्तम् उद्घाटितमासीत् अधुना भवती वक्तुं शक्नोति। विजया भगिनी एव उक्तवती इति मन्ये। विजया भगिनी न जाना अय्यर् भगिनी आम् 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 अहं तस्याः प्रमोट् टु पैनलिस्ट कृतवती, नो चेत् वीडियो आन् कर्तुं न शक्नुवन्ति। अस्तु भगिनी, मम इच्छा व्योम पाठशालायां monthly what are the expenses they are doing it. I want to know that. I can spend some meager amount, no? So every month they are asking, so I can spend at least whatever amount possible I can spend for that. So I want the details. At most the big amount will be coming on top and the small amount will be coming down. So let me choose how can it is possible for me to spend for that. It is very excellent work by Vyoma. Whatever information we are not getting it anywhere, we are searching it. But when we are going into the Vyoma, we can get all number of information. Just you mentioned it, no, 2,800 information. It's also in video, that is, and also in audio. Everything we can get it. Excellent work doing by this Vyoma people. All are devatas only. देवभाषा अस्ति खलु, एतद् संस्कृतभाषा देवभाषा, अतः सर्वे देवाः एव. मम चिन्तनमस्ति, I am going to spend some money for luxurious activities, no? I am going to stop everything. When I am thinking all these people, I am just feeling the horripilation on my hand. Very, very excellent work these people are doing. They are devatas only. Nishayena. Dhanyavadalu. So much. Venkatanna will you can write to us Bhagini. Bhavati likhati chet vayam sarvam ज्ञापयामः, मेल माध्यमेन ज्ञापयामः अवश्यम्. अस्तु भगिनि, धन्यवादः. अधुना चन्द्रा रामन्. Yes, good evening. If you don't mind, I'll speak in English. Sure. So I have to I'm sorry, my video camera is not working properly, so if you don't mind, I will just use the audio. So I have two points that I would like to mention. One is an observation from your lecture, which was extremely well researched. Something that I wasn't expecting out of this was the contemporary lifestyle of the society and how people were organized into a society during the time of these great poets. As particularly, just to recollect one of those, I think it was in Bhairava poet and Bana's time, that there were female students going into co-educational institutions. Something that is an eye-opener, because we always thought that women were segregated or were not allowed to, study, or were kept in, not sent to gurukuls. But here, something that's an extremely eye-opening thought, that how women shared the society's responsibilities, particularly the educational system, very equally with the male counterparts. And given that this was in the 6th and 7th century AD, it is something very illuminating. And I would request, if not from the gender perspective, but how was the society organized? Is there more information that while you collected in your research, which you could share with us? Because in the overall scheme of 1 hour lecture, I think this occupied probably about 5 or 10 minutes. But it's very intriguing because you don't come across this information amongst the historians, who don't talk so much about it, or if they have collected, it's not available except through chroniclers. But what you have gathered, and clearly poets tell something which is very unique to the society. And the information that you have gathered is so interesting that I would certainly like to know more about it, purely from an information point of view. The second is a question I have is, many of these poets, were also Vedantins. They had excellent knowledge of Dharma Shastras, as I gather from the personality profile that you provided during the lectures. And many of them, since they lived in the 6th to 8th century AD, I'm curious to know, did any of those mention anything about Adi Shankara? Because he was an Advaitin, scholar, whose information about whose existence is both doubted, not confirmed,
but whose knowledge and availability of his writing is so much available now that I don't come across any mention of him amongst the historians or the chroniclers or people who travel like Fahian or Hyun Sang, who you mentioned about them. So did any of these people who were such great scholars of Vedanta, as well as particularly even Advaita Vedanta, did any of them ever mention about his works in their in their lifestyle? Because many of these people also wrote autobiographical notes about themselves as an introduction to their kavyas. So thank you so much for this illuminating talk, but I just leave you with these two thoughts. Thank you so much to both Venkat Subramaniam sir and as well as Vishwanathan sir and all the volunteer workers of Vyoma who have benefited us so much in learning Sanskrit and also bringing so excellent programs to our knowledge. Thank you so much. Thank you. Your point is very valid, Bhrataha. I will just, if any information is got, I'll surely try to share whatever has come in between the classes, whatever was there, I have shared. If any extra information comes, I'll surely make another document and share in the same place, in the same lessons. Okay. So thank you. I'll just research on it. Thank you so much. I'll make it a point. Thank you. Thank you. So, next, Indira Shastri Bhagini. Namaste Bhagini. So happy to attend your classes. You prepared us so well. I was waiting for these kind of classes, and you made it happen. Especially starting from Valmiki and coming up to the whatever the latest we can think of. I would like to know more about it, but since the time is short, you just presented beautifully the gist of it, his background and his main kavyas and his style and all those things. Thank you so much. I really enjoyed it. I missed 2 classes, which I'm going to listen through the website. And thanks to you as a teacher. Apart from that, I cannot thank enough the Vyoma brothers and the Vyoma lab for doing such a wonderful job. Inexplicable the way they are doing the things so voluntarily and taking so many hours of work and enlightening us with so many subjects. So is grammar, the kavis, or the Aditya Hridaya, so from Mahadevan. They brought up the Vedanta also. I attended all those classes. Excellent job, excellent job. Keep it up. And I cannot thank you enough. Hats off to you all, guys. I wish I was there to help you there physically, but I cannot do that. But when I come to India, I would like to personally meet you and all. Thank you all. Thank you so much for the wonderful work. Thank you, Bhagini. Thank you so much. Next, Chandra Raman Mahodaya. Madam, I have spoken just before. Yes. Yeah, thank you. Yeah. Okay. Chitra Gurumurthy. Then in Chitra Gurumurthy Bhagini did not speak. Oh. Namo Namah. Namo Namah. I was very, very happy to have attended this program. Actually, in the initial 2-3 days, I didn't attend reading. Actually, myself and my wife, Mata Gurumurthy, she is Gurumurthy, and we were attending this program. Actually, initially we didn't realize that it will be so much information packed and it will be so much lively the way you have taken the course. And हम लोग को initially we were thinking generally Sanskrit में always Kalidasa, Valmiki, Vyasa, and all these legends only we were knowing about. But by attending this course, we were very much fortunate to know something about Bharavi, Magha, Bana, and Bhavabhuti. Actually, for last 2 months, I have been going through the Bhavabhuti Ramayana. And only after reading that Ramayana, only got to through Vyoma lab and going through that course also. But Bharavi, Magha, and Bana, it was really
eye-opener for us. It was really an eye-opener for us. And initially, actually, it was, even though Usha Madam was teaching, it was not at all, we didn't felt like a monologue. Actually. It was so lively, the classes were taken, and interspersed with Q&A sessions and chatting with whatever interactions we had. It was very good. I really enjoyed it. Of course, the last 2 days we couldn't join, but as I had once mentioned, each and every classes had each one of the classes had inspired to read. जब भी भारवी के बारे में पढ़ते हैं, तो it was like, अरे यार, from tomorrow I have to read भारवी. जब भी महाकाव्य के बारे में पढ़ते हैं, अरे यार, हमको महाकाव्य पढ़ना चाहिए. It was like we were enjoying. We are really indebted to Usha Madam and Jema Lab for introducing all these studies to us. Of course, ऐसा भी है, the secretary of Bharvi and the Alankara, whenever we are discussing with and major challenge teacher position every study. It was very good. Thanks a lot, and more to follow for further courses, I hope so. Thank you. Sure. धन्यवादः. सम्यक् उक्तवन्तः. Thank you so much. धन्यवादाः. There are some chat messages I would want to read. Some people have written in the chat. So it's a good thanks that assessment information will be sent by mail. Okay. So classes were wonderful, and thank you so much, Lata Bhagini, and yes, Rameshwari Bhagini. And you have there were some interesting things I wanted to share. Someone asked him, are there no lady poets? Female poetesses are not there in this course. Yes, I have researched about that. Maybe in the future, when I could prepare such material, I will surely share a session exclusively on poetesses. I don't promise it, but I will try for it. Okay, someone had asked for that. And then Rameshwari Bhagini had asked yesterday in the chat, by closing just before that I had read, she said, can we have a session on saints and sadhu, satpurushas also like this, not just poets? Yes, Bhagini, that's a very good suggestion. We can think of it. Shankaracharya, Ramanujacharya, yes, that's what you have written now also in the chat. Yes, we will collect some information, and whenever it will be ready, we will try to make it a course, and in future, it is a good suggestion. And I have also learned a lot in this process. I am very thankful to the students for their insightful questions also. It's like when we teach, we learn a lot. When I was doing my MA, I did not learn this much. Only my drishti was on, okay, learn about the poet, write in the exams. Okay, we were enjoying it. More drishti was on enjoying. But now gathering information and knowing them in a deeper level and at this stage of life is a very interesting experience for me as well. Thank you. Before we close, Dhanyavada. I would like to say a few words before we close, formally close. This course was initially planned for the Chittoor exam aspirants, because Chittoor exam, Samarth 4th level Chittoor exam had the Kavi Jeevitani as one of the papers. So then we were thinking of how to do this course and etc. Then I approached Usha Bhagini and asked, would you be interested in taking this course? Usha Bhagini very happily she agreed. She said that it will be my fortune to study about the poets and tell about their Jeevanam and their Kritis. Then we had a lot of discussion amongst our linguistic team and how to conduct this course in a very inspiring way. Then we came to a decision that this course should not be a course only for Chittoor exam, but it should expand the horizon and thinking of the students. So for this purpose, we laid down certain things, and Usha Bhagini researched a lot. I remember she reaching out to all the digital libraries and all the scholars, and every single point she has researched, and a lot of effort has gone into preparation of these materials for this course.
I think, but for Usha Bhagini, nobody could have done this, because she has that grit and determination to do that research activity, even for a small course like this. Normally, what we will think is, this is just a course. I can just give some information in the slides and I can get away with it. That was not the attitude with which she approached this course. She approached this course with a research attitude, and it was pointed out by one of the students also. So the students also have noted that a lot of research has gone into the course material and the contents that she has presented in this course. It was only lack of time which has made her do this course slightly in a medium pace or a rapid pace, or we could deal with Valmiki for 15 days and say that Valmiki himself we can study for 15 days. Vyasa is we can study for another 1 month. So that is the nature of these poets. They have done innumerable work, and hence studying them in a course of 15 days or in a span of 12 days is something which we are just touching the surface, scratching the surface, we can say. The other point is, this course is not an end. We are not ending this course. We are going to have that's why this course title itself, it is called Part 1. We are going to have series of poets. We want to collect information, research on enough information about further poets, and by Bhagavad Kripa we will be able to give more courses on the same title, Part 2, Part 3, etc. By Bhagavad Kripa we will be able to do that. I request Usha Bhagini to start her research on the next set of poets, and I don't think so we can find anybody better than Usha Bhagini to deliver such complicated things, because it requires to collect information about poets. You need to know Alankara Shastra a bit to understand what the Kriti is saying. You need to know a little bit of Dharma Shastra to understand what Dharmartha Kama Moksha the Kriti is trying to tell, because all these Kavis, they are focusing on Dharmartha Kama Moksha. You need to know a little bit of Vyakarna to understand that. You need to know the history, the society, the social conditions, etc. There's a lot of things you need to know, and you need to know how to present it ultimately in an online class like this. So all those qualities we could see in Usha Bhagini, and doing a course, you require a very set of multi-dimensional skills to do this kind of a course. An ordinary kavya, one text you can master and you can always deliver the kavya. But here this was not such a course. It was you have to bring information from all quarters, put it in a way it could be presented. That was the dedication with which this course was done. I'm very happy. I think all of us are happy that Usha Bhagini has given us this valuable information. So from on behalf of Vyoma and on behalf of all the students and on behalf of everybody in this Samskrita Jagat who are going to use this material, I thank Usha Bhagini for such a wonderful course, well-researched course, and taking this the small course also very seriously and delivering it to perfection, close to perfection. Of course, there is scope for improvement in all the work that we do. We will definitely improve in all the lacunas that we need to improve. Your feedback is very valuable for us. So there will be a feedback form which will come to you all through an email. Our Deepankar Bhattacharya, who is our administrator of Sanskrit from Home, and our linguistic team will send these feedback forms, and you please feel free to give the right feedback so that we can improve. It is not enough if you just praise us. You need to give us the right feedback so that we can improve. So if there are points wherein we can improve, please mention that in the feedback form or the email that you receive. Thank you very much for all the participants. The support was invaluable. This was we wanted to do a full Sanskrit course. This was fully done in Sanskrit, because the Samartha exam of Chittur, you have to write in full Sanskrit. So if you only listen to Sanskrit, you will be able to write in Sanskrit.
without any mistake. So that was the intention of this course. We may do some courses in English also later, but it is all Bhagavan's Kripa, which he decides everything in Vyoma. So thank you for all the support. I thank Sarayu, Soumya Krishnapur, and Vishwanathan, and Deepankar, and other team members, and the volunteer, Sheila Shah. Sheila Shah was the volunteer who uploaded all the course materials. So she lives in the US, and what she did was immediately after the course, for her it is morning, so she starts uploading it, and by the time you see we are in the next class, it would be already uploaded. So such was her dedication to upload the videos and other things. So I thank all the volunteers and all the Vyoma staff who have contributed for this course. Dhanyavadaha sarvebhyaha ram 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 namaskara. Thank you so much. Thank you, Usha Bhagini. Thank you, Usha. Yeah, Anna has given me as I told in the class, all the bindus were given by Anna, and it made my work very easier because I had only to collect the information and put in there. And I'm very sorry that I spoke very speedily in the beginning. I seek your apology. From next on, I'll correct myself and I'll be slower. Okay. Thank you. These two things I wanted to say, and thanks to Sheila Bhagini, volunteer, and all the people who have supported me. Deepankar, lot of Ashirvadas to you, Sarayu. Thank you so much. And Vishwanathan, very much thanks. Thanks a lot. Dhanyawad. Namo Namaha. Deepankar will do the Shanti Mantra and close. Swasti prajabhya paripalayantam nyayena margena mahim mahishaha go brahmanebhya shubhamastu nityam loka samasta sukhino bhavantu loka samasta sukhino bhavantu loka samasta sukhino bhavantu. Dhanyavadaha sarvebhya ram ram ram. We will be closing the meeting.